योपां पुष्पं वेदा पुष्पवान् प्रजावान् पशुमान् भवति चन्द्रमावा अपां पुष्पं पुष्पवान् प्रजावान् पशुमान् भवति य एवं वेदा योपामायतनं पमायतनं वेदा आयतनवान् भवति अग्निर्वा अपामायतनम् आयतनवान् भवति योऽग्नेरायतनं वेदा आयतनवान् भवति आपो वा अग्नेरायतनम् आयतनवान् भवति य एवं वेदा योपामायतनं पामायतनं वेदा आयतनवान् भवति वायुर्वा अपा मायतनम् आयतनवान् भवति वायो यो वायोरायतनं आयतनवान् भवति आपो वै वायोरायतनम् आयतनवान्भवति य एवं वेदा यो पामायतनं आयतनवान् भवति असौ वै तपन्नपामायतनम् भवति यो मुष्यतपत आयतनं आयतनवान् भवति आपो वा अमुष्यतपत आयतनम् आयतनवान् य एवं वेदा यो पामायतनं वेदा आयतनवान् भवति चन्द्रमा वा अपामायतनम् आयतनवान् भवति यश्चन्द्रमस आयतनं वेता आयतनवान् भवति आपो वै चन्द्रमस आयतनम् आयतनवान् भवति य एवं वेता योपामायतनं वेता आयतनवान् भवति नक्षत्राणि वा अपामायतनम् आयतनवान् भवति नक्षत्राणामायतनं आयतनवान् भवति आपो वै नक्षत्राणामायतनम् आयतनवान् भवति य एवं वेदा योऽपामायतनं वेद आयतनवाण् भवति पर्जन्यो वा अपामायतनम् भवति यः पर्जन्यस्यायतनं वेद आयतनवान् भवति आपो वै पर्जन्यस्यायतनम् आयतनवान् भवति य एवं वेद योऽपामायतनं वेद आयतनवाण् भवति संवत्सरो वा अपामायतनम् आयतनवाण्भवति यश्चवत्सरस्यायतनं वेद भवति आपो वै संवत्सरस्यायतनम् भवति य एवं वेदा योऽसुनावं प्रतिष्ठतां वेदा प्रत्येव ॐ राजादिराजाय साहिने नमो भयं वै कुर्महे समे